ॐ देवी शैलपुत्रै नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे। ॐ शैलपुत्री देव्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ॐ ऐं ह्रीं क्लीं शैलपुत्रै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथम दुर्गा त्रिनेत्रा। पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं। या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः।
वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां
कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्क्तुगं कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां
शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथम दुर्गा त्रिनेत्रा पाटम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलाङ्कुचां कमनीयां लावण्यां स्मेर्मुखी क्षीणमध्यानितम्बीं या देवी सर्वभूतेषु शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः।